स्वस्तये स्वस्तयो आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसूरग्निस्वस्तये देवा वन्द्रुभुवः स्वस्तये स्वस्ति नो रुद्रः पात्वं हसः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो दिते कृते स्वस्ति बन्धामनोचरेम सूर्या चन्द्रमसा विवा पुनर्ददताग्नोता जानता सङ्गमे महे स्वस्तयानन्दारक्षमरिष्टनें महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रासगौ समत्सो बृहद्यशो नावाभिवारुहेम अंहो मुजमाङ्गिरसङ्गयञ्ज स्वस्त्यात्रेयं मनसा चतार्क्षम् प्रयातवाणि शरणं प्रपद्ये स्वस्ति सम्बाधेष्वभायन्नो अस्तु यत इन्द्रभयामहे ततो नो अभायं गृहे मघावञ्झगवेदवदन्न ओतिभिर्विद्विषो विप्रदोदये त्वं हि राधस्पदे राधसो महाक्षयस्यासे विदधः तन्दुवा वयं माघवन्निन्द्रगिरवणः सुधावन्दो हवामहे इन्द्रस्परुतवृत्रः परस्पानो वरेण्यः स नो रक्षितज्जनौ समध्यमौ सपश्चात्पातु नः पुरः वन्नः पश्चादधरादुत्तरात् पुरेन्द्रनिपाय विश्वधाः आरे अस्मत्कृणहि दैव्यं भयमारे हेतीरदेवीः अद्याश्वश्वैन्द्रत्रा स्वपरे च नः विश्वाजनो दरिद्रोन् सतपदे अहादिवानक्तञ्जरक्षिषः प्रभङ्गीशूरो मघवातु माघः सम्मिश्रो वीर्यायकाम् उपादे बाहूर्षाणाशतक्रतो नियावज्रं मिलिक्षरूः शान्ता पृथिवी शिवमन्तरिक्षन्द्यौर्नो देव्यवायन्नो अस्तु शिवादिशः प्रदिश उद्दिशो न आपो विद्युतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः